येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं तदस्य परिमाणम् इति विषयः ह्यः आसीत् न? तदस्य परिमाणम् इति सूत्रं ह्यः समाप्तमिति मन्ये। संख्यायाः संज्ञासङ्घसूत्र अध्ययनेषु इति अग्रिमं सूत्रम्। संख्यायाः संज्ञासङ्घसूत्र अध्ययनेषु इति दीपतं सूत्रम्। संख्यायाः तत्र के शब्दाः सन्ति? संज्ञा, संघ, सूत्र, अध्ययनम् इति एते चत्वारः शब्दाः संज्ञा, संघ, सूत्र, अध्ययनेषु इति उक्तम्। तदस्य परिमाणम् इति अत्रापि अनुवर्तते। तदस्य परिमाणम् इति अत्र अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि यथा पूर्वं भवति। तत्र संज्ञार्थे संज्ञायां स्वार्थे प्रत्ययो वाच्यः इति एकं वार्तिकमपि एतेन सह पठनीयम्। तत्र संज्ञार्थे यः प्रत्ययः अत्र भवति सः प्रत्ययः स्वार्थे भवति, तस्य विशेषार्थः तु न भवति इति एकविशेष वार्तिकं तत्र उक्तमस्ति। तदपि अस्माभिः द्रष्टव्यमस्ति। तावदेव अनुवृत्तिः अस्ति। सूत्रार्थः तु एवं भवति। तथा च तदस्य परिमाणम् इत्यर्थे प्रथमान्तात् अत्र मनोरमायां तत्र तस्य अर्थः अस्ति। तथा च तदस्य परिमाणम् इत्यर्थे किं किमस्ति? तदस्य परिमाणम् इत्यर्थे प्रथमान्तात् संख्यात्मकपरिमाणवाचिनः यथा विहितं प्रत्ययाः स्युः इत्यर्थः। यथा विहितं प्रत्ययाः भवेत् इत्यर्थः। इत्युक्ते तस्य एवम् अर्थः भवति। किञ्चित् विवरणं करोमि चेत् परिमाण समानाधिकरण प्रथमा समर्थ संख्यावाचि संख्यायाः किं भवति? प्रातिपदिक तादृश संख्यावाची प्रातिपदिकात् किं भवति? संज्ञा, संघः, सूत्रं तथा अध्ययनम् इति एतेषु चतुर्षु अर्थेषु प्रत्ययार्थः अध्ययन प्रत्ययार्थ यदा भवति। एतादृश अर्थेषु किं भवति? यथा विहितं प्रत्ययाः स्युः इत्यर्थः। तदेव परिमाणम् इत्यर्थे प्रथमान्तात् संख्यात्मकपरिमाणवाचिनः यथा विहितं प्रत्ययाः स्युः इति। पूर्वप्रत्ययाः तु आगताः सन्ति पूर्वमेव। ते प्रत्ययाः अस्मिन् अर्थेपि भवन्ति। कस्मिन् अर्थे? तदस्य परिमाणम् इत्यर्थे तत्र संख्यात्मकशब्दात् संख्यात्मकपरिमाणवाचिनः इति स्पष्टम् उक्तं। तत्र संख्यात्मकपरिमाणं यत्र भवति तत्र, अन्यथा परिमाणं तु भिन्नभिन्नपरिमाणम् अस्ति खलु। वयं चत्वारः पूर्वमपि परिमाणविषये वयं दृष्टवन्तः। अत्र संख्यात्मकपरिमाणम् इति विशिष्य आचार्येण उक्तमस्ति। तदेकं महत्वपूर्णविषयः अस्ति। संख्यायाः इति दत्तेन संख्यात्मकपरिमाणवाचिनः इति अर्थः स्वीकरणीयः।
यथा विहितं प्रत्ययाः स्युः। संज्ञायां संज्ञार्थे ये प्रत्ययाः भवन्ति, संज्ञार्थे यः प्रत्ययः भवति सः तु स्वार्थे भवति इति, तत्र विशेषार्थः न भवति इति, स्वार्थे भवति इति। तद् तस्य तदेव यद्वा द्वेकयोरिति इतिवत् संख्यामात्रवृत्तेः परिमाणिनि परिमाणिनि प्रत्ययः इति। तत्र तत्र विशेषतया एकं वाक्यम् उक्तं, यद्वा तत्र किमुक्तं, संख्यावाचकशब्देभ्यः तत्र कन् प्रत्ययः, संख्यावाचकशब्देभ्यः एतद् विशेषतया तत्र उक्तम् इति कृत्वा संख्यार्थः विशेषतया उक्तं, यद्वा द्वेकयोरिति इतिवत्, द्वेकयोर्द्विवचनैकवचन इति तत्र संख्यामात्रवृत्तेः, तत्र केवलं संख्या इति विषयः अस्ति इति कृत्वा परिमाणिनि परिमाणिनि प्रत्ययः अर्थात् संख्यात्मक परिमाणिनि प्रत्ययाः भवन्ति इत्यर्थः, संख्या विषयः भवति। तदेव तत्र विशेषतया उक्तं, संख्यात्मक परिमाणिनि प्रत्ययाः भवन्ति इति उक्तम्। संख्यावाचक शब्देभ्यः परिमाणार्थे उक्त प्रत्ययाः भवन्ति इति कारणं तत्र वयं द्वेकयोः इति वयं जानीमः, तदाथ तद् द्वेकयोर्द्विवचनैकवचनम् इति तद्वत् इति अर्थः। तत्र तावदेव वक्तव्यमस्ति, तस्य अत्र किञ्चित् दीर्घं विवरणमस्ति। द्वेकयोः इति द्वि एक इति द्विशब्दस्य एकशब्दस्य च संख्येयवृत्तित्वेपि द्वेकयोः इति समासवृत्तौ एकत्वद्वित्वपरत्वम् अभ्युपगम्यते इत्यादि विवरणमस्ति। तावदहं विवरणं प्रति इदानीं न गच्छामि, कारणं तद् बहु दीर्घः भवति पुनः। अस्तु, उदाहरणेन सह गच्छामः। पञ्चैव पञ्चकाः इति, पञ्च इत्येव पञ्चकाः इति कण् प्रत्ययान्तः शब्दः, पञ्चाः शकुनयः इति तत्र उदाहरणं पश्यामः। पञ्चैव पञ्चकाः शकुनयः, तत्र विवरणमस्ति। तत्र पञ्चकाः शकुनयः, पञ्च एव इत्यर्थे शकुनयः पक्षिणः, पञ्च पक्षिविशेषाणां संज्ञा अस्ति, पञ्चकाः इति संज्ञा अस्ति। तर्हि तत्र संज्ञा अस्ति इति कृत्वा तत्र पूर्वविहित कन् प्रत्ययः, संख्यायाः अतिशतन्तायाः कन् इति कन् प्रत्ययः भवति। कन् प्रत्ययः भवति चेत् पञ्चन् शब्दात् कन् प्रत्ययः भवति, स्वार्थे भवति, स्वार्थे भवति। तर्हि तत्र पञ्चन् शब्दः, पञ्चन् कन्, पञ्च परिमाणमस्य इत्यर्थे तत्र कन् प्रत्ययः पञ्चन् कन् का समानं नकारस्य लोपः भवति, क प्रत्यय कः ककारः अवशिष्यते, पञ्चन् इत्यस्य नकारस्य लोपः भवति, पञ्चक इति रूपं भवति। पञ्चक बहुवचनमस्ति इति कृत्वा पञ्चकाः स्वार्थे अस्ति खलु, पञ्चकाः शकुनयः। पञ्चपरिमाणमेषाम् इति वा, तस्य अपरः अर्थः नाम पञ्चपरिमाणमेषाम्, येषां परिमाणं पञ्च इति वा इत्यर्थे सः शब्दः। अन्यथा संख्ये पञ्चकः, तदेव पञ्चपरिमाणमेषाम् इति अर्थे। पुनः संख्ये संख्यार्थे भवति पञ्चजनानां समूहः, तत्रापि पञ्चकः इति। पुनः किमस्ति, सूत्रे अष्टकं पाणिनीयम् इति, पाणिनीयम् इति प्रयोगः। तत्र पाणिनीयम् इत्यर्थे अष्टाध्यायी इति वयं पठामः न, अष्टकम्, अष्टकं पाणिनीयम्, सूत्रे अष्टकं पाणिनीयम् सूत्रार्थे। तर्हि प्रथमं संज्ञा अभवत्, संघ इत्यस्य उदाहरणम् उक्तं, पञ्चकः, संख्ये पञ्चकः इति उदाहरणं। सूत्रम् इत्यस्य अष्टकं पाणिनीयम् इति, अष्टौ अध्यायाः परिमाणम् अस्य, अष्टौ अध्यायाः परिमाणम् अस्य इत्यर्थे अष्टौ अध्यायाः परिमाणम् अस्य इत्यर्थे
किं भवति अष्टौ अध्यायः परिमाणम् इत्यर्थे अष्टशब्दात् कन् प्रत्ययः अष्टशब्दः अष्टकं पाणिनीयम् इति अष्टौ अध्यायाः अस्ति अष्टन् शब्दात् कन् प्रत्ययः एवमेव समान प्रक्रिया भवति नकारलोपः अत्रापि नकारलोपः अष्टक अष्टक अध्ययनम् इत्यर्थे पञ्चकम् सूत्रे तत्र पञ्चकं सूत्रे अष्टकं पाणिनीयं संखशब्दस्य प्राणिसमूहे रूढत्वात् सूत्रं पृथक् उपात्तम् इति उक्तं संखशब्दस्य प्राणिसमूहे तत्र विशेषतया तस्य प्रयोगः रूढी अस्ति इति कृत्वा प्राणिसमूहे सूत्रम् अत्र अन्यदापि सूत्रमपि अत्र समूहः एव अस्ति परन्तु तेन किम् उक्तं तत्र विशेषतया संखशब्दः प्राणिसमूहे अत्र येषां प्राणाः भवन्ति अत्र प्राणी इत्युक्ते मानवः अपि प्राणी एव अस्ति यस्य प्राणाः सन्ति ते प्राणी इति तत्र विवरणं प्राणिसमूहे रूढत्वात् सूत्रं पृथक् उक्तम् इति उक्तम् अर्थात् तस्य आशयः नाम संखशब्दः प्राणिसमूहः इत्यत्र रूढम् अस्ति इति कृत्वा सूत्रस्य कृते पृथक् उपादानं कृतम् अन्यथा सूत्राणि अपि समूहः अस्ति खलु सूत्राणि अपि समूहः अस्ति परन्तु विशेषतया वक्तव्यं नास्ति परन्तु अत्र किमस्ति संख इति शब्दः सूत्राणां संघः इति न उच्यते सूत्राणां समूहः इति उच्यते तद् भिन्नमस्ति तत्र संघ इति रूढी अस्ति तत् प्राणिनां कृते तेन कारणेन गजानां संघः यूथः मनुष्याणां संघः प्राणिषु भवति तेन कारणेन सूत्रशब्दस्य पृथक् तस्य विवरणं कृतमिति संखशब्दस्य प्राणिसमूहे रूढत्वात् सूत्रम् इति पृथक् उपात्तम् इति तर्हि अष्टौ अध्यायाः परिमाणम् अस्य इति अष्टकं पाणिनीयम् इति प्रयोगः अध्ययनं पञ्चकम् अध्ययनम् इति पञ्चकम् अध्ययनम् इति कस्मिन् अर्थे पञ्च आवृत्तिः परिमाणम् अस्य पञ्चकम् अध्ययनं यदा पञ्चवारं पठति पञ्च आवृत्तिः केचन जनाः केचन पञ्चवारं पठति चेदेव केचन अधिगच्छन्ति केचन षड्वारं करणीयं भवति केषाञ्चन एकवारं पर्याप्तं भवति केचन कदापि न पठन्ति एवं भिन्नभिन्नप्रकाराः भवन्ति लोके तर्हि अत्र पञ्चकमध्ययनम् इति पञ्च आवृत्तिः परिमाणम् अस्य इति अध्ययनस्य इति पञ्चकम् अध्ययनम् एकं वार्तिकमस्ति तत्र स्तोमे डविधिः इति वार्तिकम् स्तोमे डविधिः इति वार्तिकम् तत्र स्तोमे डविधिः इत्यत्र किं भवति स्तोमे डविधिः एतद् वस्तुतः एतेन सम्बन्धितमस्ति तत्र सोमशब्दमुद्दिश्य तत्र संख्यावाची शब्दस्य प्रयोगः भवति तर्हि तदस्य परिमाणम् इत्यर्थे तत्र किं भवति यथा विहित प्रत्ययाः भवन्ति इति तत्र स्तोमेड् तदस्य परिमाणम् इत्यर्थे अत्र अस्ति कुत्र अस्ति तदस्य परिमाणम् इत्यर्थे संख्यावाचिनः किं भवति उपसंख्यातव्य इति शेषः इति अर्थात् तदस्य परिमाणम् इत्यर्थे संख्यावाचिनः किम् अभिधेये भवति स्तोमः यत्र अभिधेयः भवति तत्र स्तोमः इत्युक्ते वस्तुतः सोमयागे ये मन्त्राः उच्यन्ते ते स्तोमाः सोमयागस्य मन्त्राः तर्हि तत्र यत्र स्तोमः विषयः भवति तत्र तस्य परिमाणं दर्शयति तदस्य परिमाणम् इत्यर्थे संख्यावाचिनः उपसंख्यातव्यम् इति शेषः यदा उपसंख्यानम् अत्र किं करणीयम् अत्र पूर्वसूत्रस्य उपसंख्यानमस्ति किं यथा विहितं प्रत्ययाः स्युः इति कारण तत्र यत्र अयम् इदं वार्तिकम् अन्तर्भूतमस्ति
तत्र विशेष प्रत्ययस्य विधानं नास्ति तत्र यथा विहितं प्रत्ययाः इति उक्तमस्ति तेन कारणेन अत्रापि तदेव भवति यथा विहितं प्रत्ययाः भवन्ति तदस्य परिमाणम् इत्यर्थे संख्यावाचिनः यथा विहितं प्रत्ययाः स्युः तदेव उपसंख्यानस्य अत्र करणीयम् समाधार मंत्रसमूहे स्तोम शब्दः शक्तः इति कैयटः पश्यतु एकैकस्य एकैक आशयः तत्र कैयटस्य भिन्नं मतम् अस्ति अनन्तरं सोमयागे सोमयागे ये सोमगायकाः सोमयागस्य वैशिष्ट्यं नाम सोम तत्र गायकाः भवन्ति तत्र सामस्य प्रस्तुतिं कुर्वन्ति तत्र तेषां द्वारा यद् पृष्ठ्यादि मन्त्राः भवन्ति तेषां प्रस्तुतिः भवति तद् वस्तुतः स्तोम इत्युच्यते इति समाधारमन्त्रसमूहे स्तोमशब्दः शक्तः इति कैयटः मनुष्यादिसमूहे तु स्तोमशब्दः लाक्षणिकः इति सदाशयः अर्थात् तत्र किं भवति मनुष्यादिसमूहे स्तोमशब्दः लाक्षणिकः पृष्ठी इति मन्त्रसमूहः अस्ति पृष्ठी तदनन्तरं पुनः रथंतर इति मंत्रसमूहः भवति पृष्टि रथंतर तद् सर्वं प्रगीतम् इत्युच्यते तत् सर्वं यज्ञसम्बन्धी विषयाः प्रगीतम् इत्युच्यते तत्र तादृशमन्त्राणां तत्र स्तुति भवति तादृशमन्त्रैः तत्र स्तुति भवति सा स्तुति स्तोम इत्युच्यते इति सः स्तोमः एव वस्तुतः डप् प्रत्ययेन गृहीतः तत्र किमस्ति उदाहरणं पश्यतु 15 स्तोमः भवति तत्र 15 स्तोमः 15 मन्त्राः परिमाणम् अस्य इति 15 स्तोमः 15 स्तोमः 15 मन्त्राः परिमाणम् यदा तत्र परिमाणमस्ति अस्य समूहस्य इति 15 इति शब्दः 15 इति शब्दात् डप् प्रत्ययः 15 इति शब्दात् डप् प्रत्ययः भवति डप् प्रत्ययः भवति चेत् तत्र डित्वसामर्थ्यात् टिलोपः 15 अ इति भवति 15 अ 15 15 पंचदश इति रूपं भवति तत्र अपरं किमस्ति 15 अस्ति तदनन्तरं पुनः तत्र किमस्ति 17 इति अस्ति 21 अस्ति इत्यादि डप् प्रत्यये तिलोपः इति तत्र एवं 21 इति भवति खलु तत्र 21 इति अस्ति 21 मन्त्राः प्रमाणम् इति अस्य इति 21 शब्दात् डप् प्रत्ययः तत्र ति इत्यस्य लोपः भवति डप् प्रत्ययेन 21 शब्दात् तर्हि तत्र 21 इति रूपं भवति तत्र तिविंशतेर्डिति इति भवति खलु किं सूत्रमस्ति तिविंशतेर्डिति इति सूत्रेण तत्र 21 इत्यत्र लोपः तदेव अहं पश्यन् आसं तं सूत्रं न स्मृतवान् नाम तिविंशतेर्डिति इति टिलोपः भवति स्तोमशब्दस्य किञ्चित् विवरणं तत्र अस्ति अत्र किञ्चित् बहु विवरणम् अस्ति वयं तावद् वयं न पश्यामः अहं किञ्चित् एवं वक्तुम् इच्छामि एकनिमेषः एतत् पश्यतु मीमांसकास्तु पृष्ठ रथन्तरादिशब्दवाच्या प्रकीतमन्त्रसाध्या गुणवत्वेन
वर्णनात्मिका स्तुतिः स्तोमः इति स एव डप् प्रत्ययार्थः इति डप् प्रत्ययस्य अर्थः एषः अस्ति इति अस्तु स्तोम इत्यर्थे पञ्चदशः इत्यत्र अथवा अन्य यत्र डप् प्रत्ययः भवति तस्य डप् प्रत्ययस्य कः अर्थः तर्हि एषः अर्थः पश्यतु पृष्ठरथन्तरादिशब्दवाच्या प्रगीतमन्त्रसाध्या गुणवत्वेन वर्णनात्मिका स्तुतिः सोमः तर्हि पञ्चदशः इत्युक्ते अत्र कः अर्थः भवति पञ्चदश परिमाणम् अस्य समूहस्य पञ्चदश परिमाणम् अस्य इति समूहस्य इति पञ्चदशः स्तोमः इत्यर्थः भवति तर्हि प्रत्ययार्थः स्तोमः इति अस्ति अत्र प्रत्ययार्थः स्तोमः इत्यर्थे डप् प्रत्ययः भवति इति तस्य आशयः प्रगीत पञ्चदश मन्त्रपरिमाणकः स्तोमः इत्यर्थः इति तावत् पर्याप्तं वयम् अग्रे गच्छामः सोमयागेषु छन्दोगैः क्रियमाणा पृष्ठ्यादिसप्निका स्तुतिः सोमः इति मनोरमायां कौमुद्यां पश्यतु सोमयागेषु छन्दोगैः क्रियमाणा पृष्ठ्यादिसप्निका स्तुतिः सोमः इति तस्य आशयः इदानीम् एक निपातसूत्रमस्ति केषाञ्चन शब्दानां निपातनं क्रियते केचन शब्दाः अत्र निपातिताः भवन्ति के शब्दाः पङ्क्ति 20 30 40 50 60 70 80 100 इति एते सर्वे शब्दाः निपातिताः शब्दाः एते रूढिशब्दाः निपात्यन्ते एते तेषु अर्थेषु रूढि अस्ति तत्र पङ्क्ति इति वस्तुतः एक छन्दः अस्ति पङ्क्ति इति यदा वयं पङ्क्तौ उपविशतु इति वदामः पङ्क्तौ तिष्ठतु इति वदामः सा पङ्क्ति नास्ति अत्र पङ्क्ति इति पञ्चपादेषु भवन्ति इति तत्र कश्चन किं वदामः छन्दोविशेषः वैदिकछन्दः पंचपरिमाणम् अस्य इत्यर्थे पंचन शब्दात् वस्तुतः निपातितः शब्दः एषः पंचन ति अस्ति वस्तुतः ति इति प्रत्ययः निपात्यते तत्र तदेव पंचन ति अनन्तरं तस्य एवं निपातितशब्दानां प्रक्रियाविषये वयम् अस्माभिः अन्वेष्टव्यं नास्ति तद् वयम् अग्रे एतावदेव ज्ञात्वा अग्रे गच्छामः ते तत्र किं कल्पितमस्ति इत्यादिकं विवरणग्रन्थेषु भवन्ति तत्र पश्यतु यदा पङ्क्ति तत्र किमस्ति पङ्क्ति 20 इति रूढिशब्दाः तदस्य परिमाणम् इत्यर्थे पञ्चपादाः परिमाणम् अस्य इत्यर्थे पञ्चन शब्दात् तिप्रत्ययः भवति चेत् प्रकृतेः टिलोपः तर्हि पञ्च ति इति भवति पुनः चकारस्य कुत्वं भवति तर्हि पङ्क् इति भवति अनुस्वारस्य परसवर्णः भवति पङ्क्ति इति रूपं भवति पङ्क्ति इति रूपं भवति तत्र वस्तुतः एवं नग पङ्क्ति इति तत्र पञ्चन् इति शब्दात् निष्पन्नः शब्दः इति अस्माभिः ज्ञातव्यम् पंचाक्षराः पंचपदाः पंक्तिः इति अस्ति तत्र तस्य विवरणं मनोरमायां पंचाक्षराः पंचपदाः पंक्ति इति छन्दशास्त्रे इति एकैक तत्र एवं एतस्य विषये मतद्वयमस्ति एते शब्दाः अव्युत्पन्नाः इति केषाञ्चन मतम् एते शब्दाः व्युत्पन्नाः इति केषाञ्चन मतम् एते अव्युत्पन्नाः शब्दाः इति एते अव्युत्पन्नाः शब्दाः भवन्ति इति वार्तिककारस्य मतम् एते अव्युत्पन्नाः शब्दाः इति
परन्तु महाभाष्यकारस्य पक्षः एते शब्दाः व्युत्पन्नाः शब्दाः इति भवन्ति। तर्हि एवं पक्षद्वयम् एतेषां शब्दानां विषये सन्ति। व्युत्पन्नपक्षः वा भवतु अव्युत्पन्नपक्षः वा भवतु प्रातिपदिकसंज्ञा तु अर्थवदधातुरप्रत्ययप्रतिनिधिः तु अव्युत्पन्नपक्षे तु तथा भवति, अन्यथा तु कृत्तद्धितसमासः इति भवति। प्रातिपदिकत्वं तु भवत्येव, तेन तस्य अग्रे क्रियाः भवन्ति। अव्युत्पन्नपक्षे तु अर्थवदधातुरप्रत्ययप्रातिपदिकमिति प्रातिपदिकसंज्ञा करणीया। किं किमस्ति? विंशति इति शब्दः अस्ति। विंशति इति शब्दः अस्ति। अत्र विंशति इति शब्दस्यापि एवमेवं काल्पनिकी अस्ति। तत्र द्वौ दशतौ इति शब्दात् परिमाणमस्ति इति संघस्य इति विंशतिः इति शब्दः भवति। द्वौ दशतौ, दशानां वर्गः दशत्, दशानां वर्गः दशत्। केवलम् एकवारं कौतुकार्थं पश्यामः तावदेव। इदानीं पश्यतु, अत्र अस्ति दशानां पश्यतु, दशानां वर्गः दशन्, पञ्चशतौ वर्गे इति वक्ष्यते। अग्रे सूत्रमस्ति द्वौ दशतौ परिमाणम् अस्य संख्यस्य इति विंशति। तत्र प्रत्ययः अस्ति शतिच् प्रत्ययः, प्रकृतेः विन् भावः च, एतत् सर्वं निपातितमस्ति। तत्र अनुस्वारश्च अत्र संज्ञाग्रहणम् अनुवर्तते। यदा तथा च गवां विंशति इति भवति। गवां विंशति, यदा विंशति गवां समूहः गवां विंशति इति भवति। एवं त्रिंशदादौ अपि त्रयः, पश्यतु अत्र त्रयः दशतः परिमाणम् अस्य संख्यस्य इति त्रिंशत्। तत्र षट् प्रत्ययः, प्रकृतेः त्रिन् भावः। चत्वारः दशतः परिमाणम् अस्य संख्यस्य इति चत्वारिंशत्, षट् प्रत्ययः, प्रकृतेः चत्वारिं भावश्च। सर्वं काल्पनिकं निपात्यते। पञ्च दशतः परिमाणम् अस्य इति संख्यस्य 50, षट् प्रत्ययः, प्रकृतेः पञ्च आदेशः। षड् दशतः परिमाणम् अस्य संख्यस्य इति 60, ति प्रत्ययः, प्रकृतेः षष्, ज्येष्ठभावश्च। सप्त दशतः परिमाणं संख्यस्य इति 70, ति प्रत्ययः। नलोप इति नकारलोपः, नलोप प्रातिपदिकात्। अष्टौ दशतः परिमाणम् अस्य इति संख्यस्य इति अर्थः अशीति, 80, ति प्रत्ययः, प्रकृतेः अशी इति आदेशः। नव दशतः परिमाणम् अस्य संख्यस्य इति 90, ति प्रत्ययः, नलोपः प्रातिपदिकात्। दश दशतः परिमाणम् अस्य संख्यस्य इति 100, तप्रत्ययः श आदेशः च, श आदेशश्च। एतत् सर्वं भाष्ये स्पष्टम् इति। इतोपि पठनीयं चेत् महाभाष्यं पश्यतु, महाभाष्यं पठतु इति अर्थः। महाभाष्ये उक्तमस्ति एतत् सर्वम्। एतानि अव्युत्पन्नप्रातिपदिकानि इति भाष्ये निष्कर्षः इति। एतानि अव्युत्पन्नप्रातिपदिकानि इति भाष्ये निष्कर्षः। तर्हि महाभाष्यकारस्य मतानुसारम् एवं तत्र मतद्वयम्, एकम् उक्तवान्, वार्तिककारः तु एतान् अव्युत्पन्नपक्षे प्रतिपादितमस्ति, भाष्ये तु व्युत्पन्नपक्षेपि प्रतिपादितमस्ति। तेन कारणेन एते प्रत्ययाः तत्र कल्पिताः सन्ति। तेन तावदेव एतस्मिन् विषये वक्तव्यमस्ति। अत्र मनोरमाकारः वदति एतानि अव्युत्पन्नानि इति प्रातिपदिकानि इति भाष्ये निष्कर्षः इति। कुत्रचित् एवं दृश्यते, एते अव्युत्पन्नानि इति वार्तिककारस्य मतं, व्युत्पन्नानि इति भाष्यकारस्य मतम्। अन्ततो गत्वा एते सर्वे शब्दाः निपातिताः शब्दाः।
अग्रिमं सूत्रं प्रति गच्छामः। पञ्चदशतौ वर्गे वा, पञ्चदशतौ वर्गे वा इति अग्रिमं सूत्रम्। पञ्चदशतौ वर्गे वा इति त्रिपदं सूत्रम्। तदस्य परिमाणम् इत्येव विषयः अनुवर्तते। तदस्य परिमाणम् इति विषयः अग्रे। तत्र किं वदति? पञ्चदश वा परिमाणम् अस्य वर्गस्य इत्यर्थे, अस्य वर्गस्य इत्यर्थे एतौ शब्दौ निपात्येते। निपातनमस्ति अत्रापि विधिसूत्रं। निपातनं क्रियते कस्मिन् अर्थे? तदस्य परिमाणम् इति। वर्गः यदा अभिलषितः भवति अर्थः, तत्र पञ्चत् दशत् एतयोः द्वयोः डति प्रत्ययान्तशब्दयोः तदस्य परिमाणम् इत्यर्थे यत्र वर्गः अभिधेयः भवति तत्र विकल्पेन निपात्यते। वैकल्पिकमस्ति, विकल्पेन निपात्यते। तर्हि रूपद्वयं भवति। निपातपक्षे तु पञ्चत् दशत् इति भवति, अन्यथा तु तत्र रूपद्वयं दृश्येत। अन्यथा तु कन् प्रत्ययः भूत्वा पञ्चकः दशकः इति अपरं रूपमपि भवति। पञ्च परिमाणम् अस्य, वर्गः समूहः, पञ्च परिमाणम् अस्य वर्गस्य इति। अस्य समूहस्य पञ्च परिमाणमस्ति। तत्र पञ्च वस्तु वा भवतु, पञ्च जनाः वा भवतु, तर्हि तस्मिन् अर्थे पञ्चत् इति शब्दः निपात्यते। पञ्चत्। एवं दश परिमाणम् अस्य इति भवति चेत् दशत् इति भवति। दशत् पञ्चत् भवति, अन्यथा दशत् भवति। पक्षे तद् अयम् इदं निपातनं वैकल्पिकमस्ति। निपातितशब्दान् वैकल्पिकनिपातनमस्ति पञ्चत् दशत्। यदि निपातनपक्षः नास्ति, अपरपक्षे तु संख्यायाः अतिशतन्तायाः कन् इति सूत्रेण तत्र कन् प्रत्ययः भवति। कन् प्रत्ययः भवति चेत् पूर्वोक्तप्रकारेण पञ्चकः दशकः इति रूपं भवति। अग्रिमं सूत्रं त्रिंशच्चत्वारिंशतः ब्राह्मणे संज्ञायां डन्। त्रिंशच्चत्वारिंशतः, त्रिंशत् शब्दः, चत्वारिंशत् शब्दः। ब्राह्मणग्रन्थानां विषये संज्ञार्थे डन् प्रत्ययः स्यात्।